अथ 87तमः सर्गः। गुहस्य वचनम् श्रुत्वा भरतो भृशमप्रियम् ध्यानम् जगाम तत्रैव यत्र तच्छ्रुतमप्रियम्। सुकुमारो महासत्त्वः सिंहस्कन्धो महाभुजः पुण्डरीकविशालाक्षस्तरुणः प्रियदर्शनः। प्रत्याश्वस्य मुहूर्तम् तु कालम् परमदुर्मणाः ससाद सहसा तोत्रैर्हृदि विद्ध इव द्विपः। भरतम् मूर्च्छितम् दृष्ट्वा विवर्णवदनो गुहः बभूव व्यथितस्तत्र भूमिकम्पे यथा द्रुमः। तदवस्थम् तु भरतम् शत्रुघ्नोऽनन्तरस्थितः परिष्वज्यरुरोदोच्चैर्विसञ्ज्ञः शोककर्षितः। ततः सर्वाः समापेतुर्मातरो भरतस्य ताः उपवासकृशादीना भर्तृव्यसनकर्षिताः। ताश्च तम् पतितम् भूमौ रुदत्यः पर्यवारयन् कौसल्या त्वनुसृत्यैनम् दुर्मनाः परिषस्वजे। वत्सला स्वम् यथा वत्समुपगृह्य तपस्विनी परिपप्रच्छ भरतम् रुदती शोकलालसा। पुत्रव्याधिर्न ते कच्चिच्छरीरम् प्रतिबाधते अस्य राजकुलस्याद्य त्वदधीनम् हि जीवितम्। त्वाम् दृष्ट्वा पुत्रजीवामि रामे सभ्रातृके गते। वृत्ते दशरथे राज्ञनाथ एकस्त्वमद्यनः कच्चिन्न लक्ष्मणे पुत्र श्रुतम् ते किञ्चिदप्रियम्। पुत्रे वाह्येकपुत्रायाः सह भार्ये वनम् गते समुहूर्तम् समाश्वस्य रुदन्नेव महायशाः। कौसल्याम् परिसान्त्येदम् गुहम् वचनमब्रवीत् भ्राता मे क्वावसद्रात्रौ क्व सीता क्व च लक्ष्मणः। अस्वपच्छयने कस्मिन् किम् भुक्त्वा गुहशंसमे। सोऽब्रवीद्भरतम् हृष्टो निषादाधिपतिर्गुहः यद्विधम् प्रतिपेदे च रामे प्रियहिते तिथौ। अन्नमुच्चावचम् भक्ष्याः फलानि विविधानि च रामायाभ्यवहारार्थम् बहुशोपहृतम् मया। तत्सर्वम् प्रत्यनुज्ञासीद् रामः सत्यपराक्रमः न हि तत्प्रत्यगृह्णात् स क्षत्रधर्ममनुस्मरन्। न ह्यस्माभिः प्रतिग्राह्यम् सखे देयम् तु सर्वदा इति तेन वयम् सर्वे अनुनीता महात्मना। लक्ष्मणेन यदानीतम् पीतम् वारिमहात्मना औपवास्यम् तदाकार्षीद्राघवः सह सीतया। ततस्तु जलशेषेण लक्ष्मणोऽप्यकरोत्तदा। वाग्यतास्ते त्रयः सन्ध्याम् समुपासन्त संहिताः। सौमित्रिस्तु ततः पश्चादकरोत् स्वास्तरम् शुभम् स्वयमानीय बर्हींषि क्षिप्रम् राघवकारणात्। तस्मिन् समाविशद्रामः स्वास्तरे सह सीतया। प्रक्षाल्य च तयोः पादौ व्यपाक्रामत्स लक्ष्मणः। एतत्तदिङ्गुदीमूलमिदमेव च तत्तृणम् यस्मिन् रामश्च सीता च रात्रिम् ताम् शयिता बुभौ। नियम्य पृष्ठे तु तलाङ्गुलित्रवाञ्छरैः सुपूर्णा विशुधी परम् तपः। महद्धनुः सज्जमुपोह्य लक्ष्मणो निशामतिष्ठत्परितोऽस्य केवलम्। ततस्त्वहम् चोत्तमबाणचापभत्स्थितो भवम् तत्र स यत्र लक्ष्मणः। अतन्द्रितैर्ज्ञातिभिरात्तकार्मुकैर्महेन्द्रकल्पम् परिपालयंस्तदा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 87तमः सर्गः।